रघुवंशं महाकाव्यं प्रथमसर्गः मूलपाठः। वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। क्व सूर्यप्रभवो वंश क्व चाल्पविषया मतिः तितिर्षुर्दुस्तरं मोहादुडुपे नाश्मि सागरम्। मंदः कवि यशः प्रार्थी गमिष्यामुपहास्यताम् प्राञ्जुलभ्ये फले लोभादुद्बाहुरिव वामनः। अथ वाकृतवाग्द्वारे वंशेऽस्मिन् पूर्वसूरिभिः मणौ वज्रसमुत्कीर्णे शूद्रस्येवास्ति मे गतिः। सोऽहमाजन्मशुद्धानामाफलोदयकर्मणाम् आसमुद्रक्षितिसानामानाकररथवर्त्मनाम्। यथा विधियुताग्नीनां यथा कामाचितार्थिनां यथापराधदण्डानां यथा कालप्रबोधिनाम्। त्यागाय संवृतार्थानां सत्याय मितभाषिणां यशसे विजिगीषूणां प्रजायै गृहमेधिनाम्। शैशवे अभ्यस्तविद्यानां यौवने विषयेशिणां वार्धके मुनिवृत्तीनां योगेनान्ते तनुत्यजाम्। रघूणामन्वयं वक्षे तनुवागविभवोऽपि सन् तद्गुणैकर्णमागत्य चापलाय प्रचोदितः। तं सन्तः श्रोतुमर्हन्ति सदसद्व्यक्तिहेतवः हेम्नः संलक्ष्यते ह्यग्नौ विशुद्धीक्षामि कापि वा। वैवस्वतो मनुर्नाम माननीयो मनीषिणाम् आसीन्महीक्षितामाद्य प्रणवश्छन्दसामिव। तदन्वये शुद्धिमतिः मत्प्रसूतः शुद्धिमत्तरः दिलीप इति राजेन्दु इन्दुक्षीरनिधाविव। व्यूढो रश्को वृखस्कन्ध सालप्रांशु महाभुजः आत्मकर्म क्षमं देहं क्षात्रो धर्म इवाश्रितः। सर्वातिरिक्तसारेण सर्वतेजोभिभाविना स्थितः सर्वोन्नतेर्नोर्वीक्रान्त्वा मेरुरिवात्मना। आकारसदृश प्रज्ञ प्रज्ञया सदृशागमः आगमक्षदृशारम्भ आरम्भ सदृशोदयः। भीमकान्तैर्नृपगुणैः स बभूवोपजीविनाम् आदृश्य स्वभिगम्यश्च यादौ रत्नैरिवार्णव। रेखामात्रम् अपि क्षुण्णादामनो वर्त्मनः परम् न व्यतीयुः प्रजास्तस्य नीयन्तुर्नेमिवृत्तयः। प्रजानामेव भूत्यर्थं स ताभ्यो बलिमगृहीत् सहस्रं गुणमुत्स्रष्टुम् आदत्ते हीरशं रवि। सेनापरिच्छदस्तस्य द्वयमेवार्थसाधनम् शास्त्रेष्वकुण्ठिता बुद्धि मौर्वी धनुषी चातताम्। तस्य संवृतमन्त्रस्य गूढाकारिङ्गितस्य च फलानुमेया प्रारम्भा संस्कारा प्राक्तना इव। जुगोपात्मानमन्त्रस्तो भेजे धर्मं मनातुरः अगृद्धनुराददेशोर्धं मत्सक्तः सुक्ष्मन्वभूत्। ज्ञाने मौनं क्षमासक्तौ त्यागे श्लाघा विपर्ययः गुणा गुणानुबन्धित्वा तस्योष प्रसवा इव। अनाकृष्टस्य विषयैर्विद्यानां परदृष्वनः तस्य धर्मरतेराशीत् वृद्धत्वं जरसा विना। प्रजानां विनयाधानाद् रक्षणाद् भरणादपि स पिता पितरस्तासां केवलं जन्म हेतवः। स्थित्यै दण्डयतो दण्ड्यान् परिणेतुः प्रसूतये अप्यर्थकामौ तस्यास्तां धर्म एव मनीषिणः।
तुदोहगामस यज्ञाय शस्याय मघवा दिवम् सम्पद्विनियमेनोभौ ददतुर्भुवनद्वयम् न किलानुययुस्तस्य राजानो रक्षितुर्यसः व्यावृता यत्परस्वेभ्य श्रुतौ तस्करता स्थिता द्वेष्योऽपि सम्मतः शिष्टः तस्यार्तस्य यथौषधम् त्याज्यो दृष्टः प्रियोऽप्यासी दुर्गली उर्गक्षता तं वेधा विदधे नूनं महाभूतः समाधिना तथा हि सर्वे तस्याशन् परार्थैकफला गुणाः स वेला प्रबलयां परीकीकृतसागराम् अनन्यशासनामुर्वीं ससासैकपुरीमिव तस्य दाक्षिण्यरूढेन नाम्ना मगधवंशजाम् पत्नी सुदक्षिणेत्यासीदध्वरस्यैव दक्षिणा कलत्रवन्तमात्मानम् अवरोधे महत्यपि तया मेने मनस्विन्या लक्षम्या च वसुधाधिपः तस्यामात्मानुरूपायामात्मजन्मसमुत्सुकः विलम्बितफलैकालं स निनाय मनोरथै सन्तानार्थाय विधये स्वभुजादवतारिता तेन धूर्जगतो गुर्वीं सचिवेषु निचिक्षिपे अथाभ्यर्च विधातारं प्रयतौ पुत्रकाम्यया तौ दम्पती वसिष्ठस्य गुरोर्जग्मतुराश्रमम् स्निग्धगम्भीरनिर्घोषम् एकं स्यन्दनमास्थितौ प्रावृष्ण्यं पयोवाहं विद्युदैरावताविव मा भूदाश्रमपीडेति परिमेयः अनुभावविशेषात्तु सेनापरिवृताविव सेव्यमानौ सुखस्पर्शैः सालनिर्यासगन्धिभिः पुष्परेणुत्किरैवातैराधूतवनराजिभिः मनोभिरामः शृण्वन्तौ रथनेमि स्वनोन्मुखैः षड्संवादिनीः केका द्विधा भिन्ना शिखण्डिभिः परस्पराक्षिप्तसादृश्यम् दूरोज्झितवर्त्मसु मृग्वद्वन्द्वेषु पश्यन्तौ स्यन्दनाबद्धदृष्टिषु श्रेणिबन्धाद्वितन्वद्भिर्स्तम्भां तोरणस्रजं सारसैकलनिर्ह्रादैः क्वचिदुन्मिताननौ पवनस्यानुकूलत्वात् प्रार्थना सिद्धिसंसिनः रजोभिस्तुरगोत्कीर्णैरस्पृष्टालकवेष्टनौ सरसीस्वरविन्दानां वीचिविक्षोभशीतलम् आमोदमुपजिघ्रन्तौ श्वनिःश्वासानुकारिणम् ग्रामेष्वात्मविसृष्टेषु यूपचिह्नेषु यज्वनाम् अमोघा प्रतिगृह्णन्ता वर्ग्यानुपदमाशिषः अय्यङ्गवीनमादाय घोषवृद्धानुपस्थितान् नामधेयानि पृच्छन्तौ वन्यानां मार्गशाखिनाम् प्राप्यभिख्यातयोराशीद् व्रजतो शुद्धवेशयो हिमनिर्मुक्तयोर्योगे चित्रा चन्द्रमशौरिव तत्तद्भूमिपतिपत्न्यै दर्शयन् प्रियदर्शनः अपि लङ्घितमध्वानं बुबुधेन बुधोपमः स यशः प्रापदाश्रमं श्रान्तवाहनः सायं संयमिनस्तस्य महर्षेर्महिषी सखः वनान्तरादुपावृत्तैः समित्कुशफलाहरैः पूर्यमाणम् अदृश्याग्निर्प्रत्युदातैस्तपस्विभिः आकीर्णं ऋषिपत्नीनामुटजद्वाररोधिभिः अपत्यैरिव निवार भागधेयोचितैः मृगैः सेकान्ते मुनिकन्याभिस्ततः क्षणोचितवृक्षकम् विश्वासाय विहङ्गानामालवालाम्बुपायिनाम् आतपात्यय संक्षिप्त निवाराशु निगन्धि निषादिभिः मृगैवर्तितमो रोमन्थं मुटजाङ्गनभूमिषु
अभ्युत्थिताग्निपिशुनैरतिथीनां श्रमोन्मुखान् पूनानं पवनोद्धूतैर्धूमैराहुतिगन्धिभिः कथयन्तारमादिश्य धुर्यान् विश्रामयेतिशः तामारोहयत्पत्नीं रथादवततार च युष्मै सभ्यास भार्याय गोप्त्रे गुप्ततमेन्द्रियाः अर्हणामर्हते चक्रुर्मुनयो नयचक्षुषे विधे सायन्तनस्यान्ते सददर्श तपोनिधिम् अन्वासितम् अरुन्धन्त्या स्वाहयेव हविर्भुजम् तयोर्जगृहतुः पादान् राजा राज्ञी च मागधी तयो गुरुपत्नी च प्रीत्या प्रतिननन्दतु तमातिथ्य क्रियाशान्त रथक्षोभ परिश्रमम् प्रपच्छ कुशलं राज्ये राज्याश्रमं मुनिम् अथाथर्वनिधिस्तस्य विजितारि पुरः पुर अर्थामर्धपतिर्वाचं माददे वदतां वर उपन्नं ननु शिवं सप्तस्वङ्गेषु यस्य मे दैवीनां मानुषीणां च प्रतिहर्ता त्वमापदाम् तव मन्त्रकृतो मन्त्रैर्दूरात् प्रशमितारिभिः प्रत्यादिश्यन्त इव मे दृष्टलक्ष्यविधस्सराः हा हविरावर्जितं होतास्त्वया विधिवदग्निषु वृष्टिर्भवति सस्यानाम् अवग्रहविशोषिणाम् पुरुषायुषजीविन्यो निरातङ्का निरीतयः यन्मदीया प्रजास्तस्य हेतुस्तद्ब्रह्मवर्चसम् त्वय्येवं चिन्त्यमानस्य गुरुणा ब्रह्मयोनिनां सानुबन्धाः कथं न स्युः सम्पदो मे निरापदः किं तु बद्ध्वां तवैतस्याम् अदृष्टसदृशप्रजम् न मामवति सद्वीपा रत्नसूरीरपि मेदिनी नूनं मत्तः परं वंस्याः पिण्डविच्छेददर्शिनः न प्रकामं भुजः श्राद्धे स्वधा संग्रह तत्पराः मत्परं दुर्लभं मत्वा नूनमावर्जितं मया पयः पूर्वैः सनिश्वासैर्कवोष्णम् उपभुज्यते सोऽहमिज्ञा विशुद्धात्मा प्रजालोपनिमीलितः प्रकाशश्चाप्रकाशश्च लोकालोक इवाचलः लोकान्तरः सुखं पुण्यं तपोदानसमुद्भवम् सन्ततिः शुद्धवंस्या हि परत्रेय च शर्मणे तया हीनं विधातर्मां कथं पश्यन्न दूयसे सिक्तं स्वयमिव स्नेहात् वन्ध्यम् आश्रमवृक्षकम् असह्यपीडं भगवन् ऋणम् अन्त्यम् अवेहि मे अरुन्तुन्दम्यवालानं मा निर्वाणस्य दन्तिनः तस्मान्मुच्ये यथा तात संविधातुं तथार्हसि इक्ष्वाकूणां दुरापेर्थे त्वदधीना हि सिद्धयः इति विज्ञापितो राज्ञा ध्यानस्तीमितलोचनः क्षणमात्रं ऋषिस्थस्तौ सुप्तमीन इव हृदा सोऽपश्यत् प्रणिधानेन सन्तते स्तम्भकारणम् भावितात्मा भुवो भर्तुर्रथैनं प्रत्यबोधयत् पुरा सक्रम् उपस्थाय तवोर्विं प्रति यास्यतः आसीत् कल्पतरुच्छायाम् आश्रिता सुरभिपथिः धर्मलोभयाद्राज्ञीं ऋतुष्णातामिमां स्मरन् प्रदक्षिणां क्रियार्हायां तस्यां त्वं साधुनाचरः अवजानासि मां यस्मादतस्ते न भविष्यति मत्प्रसूतिमनाराध्य प्रजेति त्वां सशापशा शशापो न त्वया राजन् च सारथिना श्रुतः न दत्याकाशगङ्गाया स्रोतस्युद्याम दिग्गजे ईप्सितं तदवज्ञानात् विद्धि सार्गलमात्मनः प्रतिबध्नाति हि श्रेयः पूज्यपूजा व्यतिक्रमः हविषे दीर्घशत्रस्य शाचेदानीं प्रचेतसः भुजङ्गपीहि तद्वारं पातालम् अधितिष्ठति
श्रुतां तदीयां सुरभे कृत्वा प्रतिनिधिं शुचिः आराधय सपत्नीका प्रीता कामदुधाहिषा इति वादिन एवास्य होतुराहुतिसाधनम् अनिन्द्यानन्दिनी नाम धेनुरावभृते वनात् ललाटोदयमाभुग्नं पल्लवस्निग्धपाटला बिभ्रति श्वेतरोमाङ्कं सन्ध्यैव शशिनं नवम् भुवं कोष्णेन कुण्डोऽग्नि मेध्येनावभृतादपि प्रस्रवेणाभिवर्षन्ति वत्सलोकप्रवर्तिना रजकणैः स्पृशद्भिगात्रमन्तिकात् तीर्थाभिषेकजां शुद्धिमादधानामहीक्षिता तां पुण्यदर्शनां दृष्ट्वा निमित्तज्ञ तपोनिधिः याज्ञम् आसञ्चितावध्य प्रार्थनं पुनरब्रवीत् अदूरवर्तिनीं सिद्धिं राजन् विगणयतात्मनः उपस्थितेयं कल्याणी नाम्नी कीर्तित एव यत् वन्यवृत्तिरिमां शश्वदात्मानुगमनेन गां विद्यामभ्यसनेनैव प्रसादयितुर्म अर्हसि प्रस्थितायां प्रतिष्ठेथा स्थितायां स्थितिमाचरे निषण्णायां निषीदास्यां पीताम्भसि पिबेरपः वधुर्भक्तिमती चैनाम् अर्चितां मातपोवनात् प्रयता प्रातरन्वेतु सायं प्रत्युद्व्रजेदपि इत्याप्रसादादस्यास्त्वं परिचर्या परो भव अविघ्नम् अस्तु ते स्थेया पीतेव धुरिपुत्रिणाम् तथेति प्रतिजग्राह प्रीतिमान् स परिग्रह आदेशं देशकालज्ञ शिष्यः शासितुरानतः अथ प्रदोषे दोषज्ञ संवेशाय विशाम्पतिम् सूनु सूनृतवाक्स्रष्टुः विससर्जोर्जितस्त्रियम् सत्यामपि तपःसिद्धौ नियमापेक्षया मुनिः कल्पविकल्पयामास वन्यामेवास्य संविधाम् निर्दिष्टां कुलपतिना सपर्णशालाम् अध्यास्य परयत परिग्रह द्वितीयः तच्छिष्याध्ययनं निवेदितावसानाम् संविष्टः कुशशयने निशां निनाय इति रघुवंशमहाकाव्यस्य प्रथमः सर्गः समाप्तम् धन्यवादः।